श्रीपार्वती अष्टोत्तरशतनामावली ॐ पार्वत्यै नमः ॐ महादेव्यै नमः ॐ जगन्मात्रे नमः ॐ सरस्वत्यै नमः ॐ चण्डिकायै नमः ॐ लोकजनन्यै नमः ॐ सर्वदेवादिदेवतायै नमः ॐ गौर्यै नमः ॐ परमाय नमः ॐ ईशायै नमः ॐ नगेन्द्रतनयाय नमः ॐ सत्यै नमः ॐ ब्रह्मचारिण्यै नमः ॐ सर्वाण्यै नमः ॐ देवमात्रे नमः ॐ त्रिलोचन्यै नमः ॐ ब्रह्मण्यै नमः ॐ वैष्णव्यै नमः ॐ रौद्र्यै नमः ॐ कालरात्र्यै नमः ॐ तपस्विन्यै नमः ॐ शिवदूच्यै नमः ॐ विशालाक्षै नमः ॐ चामुण्डायै नमः ॐ विष्णुसोदरयै नमः ॐ चित्कलाय नमः ॐ चिन्मयाकारायै नमः ॐ महिषासुरमर्दिन्यै नमः ॐ कात्यायिन्यै नमः ॐ कालरूपायै नमः ॐ गिरिजायै नमः ॐ मेनकात्मजायै नमः ॐ भवान्यै नमः ॐ मातृकायै नमः ॐ श्रीमात्रे नमः ॐ महागौर्यै नमः ॐ रामायै नमः ॐ शुचिस्मिताय नमः ॐ ब्रह्मस्वरूपिण्यै नमः ॐ राज्यलक्ष्म्यै नमः ॐ शिवप्रियायै नमः ॐ नारायण्यै नमः ॐ महाशक्त्यै नमः ॐ नवोढायै नमः ॐ भग्यदायिन्यै नमः ॐ अन्नपूर्णायै नमः ॐ सदानन्दाय नमः ॐ यौवनाय नमः ॐ मोहिन्यै नमः ॐ अज्ञानसूज्यै नमः ॐ ज्ञानगम्यायै नमः ॐ नित्यायै नमः ॐ नित्यस्वरूपिण्यै नमः ॐ कमलायै नमः ॐ कमलाकारायै नमः ॐ रक्तवर्णायै नमः ॐ कलानदये नमः ॐ मधुप्रियायै नमः ॐ कल्याण्यै नमः ॐ करुणायै नमः ॐ जनस्तानाय नमः ॐ वीरपत्न्यै नमः ॐ विरूपाक्षै नमः ॐ वीरादितायै नमः ॐ हेमाभासाय नमः ॐ सृष्टिरूपायै नमः ॐ सृष्टिसंहारकारिण्यै नमः ॐ रञ्जनायै नमः ॐ यौवनाकारायै नमः ॐ परमेशप्रियायै नमः ॐ परायै नमः ॐ पुष्पिण्यै नमः ॐ पुष्पाकारायै नमः ॐ पुरुषार्धप्रदायिन्यै नमः ॐ महारूपायै नमः ॐ महारौद्र्यै नमः ॐ कामाक्षै नमः ॐ वामदेव्यै नमः ॐ वरदायै नमः ॐ वयनासिन्यै नमः ॐ वाग्देव्यै नमः वं वचन्यै नमः वं वाराह्यै नमः वं विश्वतोषिण्यै नमः वों वर्धनीयायै नमः वं विशालाक्षायै नमः वं कुलसम्पत्प्रदायिन्यै नमः वं अर्धदुःखेददक्षायै नमः वं अम्बायै नमः ं निखिलयोगिन्यै नमः ॐ सदा पुरस्तायिन्यै नमः ॐ तरुर्मूलतलङ्गतायै नमः वों हरवाहसमायुक्तमोक्षपरायणाय नमः ॐ दरादरभवायै नमः ॐ मुक्तायै नमः ॐ वरमन्त्रायै नमः ॐ कर्मप्रदायै नमः ॐ कल्याण्यै नमः ॐ वाग्भव्यै नमः ॐ देव्यै नमः ॐ क्लीङ्कारिण्यै नमः ॐ संविदे नमः ॐ ईश्वर्यै नमः ॐ ह्रीङ्कारबीजाय नमः ॐ श्याम्भव्यै नमः प्रणवात्मिकायै नमः ॐ श्रीमहागौर्यै नमः ॐ सुभप्रदायै नमः